योगः कर्मसु कौशलम डॉक्टर आनंद कुमार जैन सहायक आचार्य जैन बौद्ध दर्शन विभाग काशी हिंदू विश्वविद्यालय वाराणसी। विश्वस्य सर्वेष्वपि देशेषु भारतदेशः स्वज्ञान विज्ञान परंपरया वैशिष्ट्यं भजते। इयं परंपरा न केवलं भारताय अपितु संपूर्ण विश्वाय हितकारिणी विद्यते। वस्तुतः एतस्याः परंपरायाः मूले वसुधैव कुटुम्बकम् इति भावना निहिता अस्ति। अनया परंपरया सर्वेषामपि जनानां कल्याणं भवति। एषा परंपरा ज्ञान विज्ञानयस्य पोषिका च भवति। अस्यां महत्यां परंपरायां जगदुपकारकः अस्ति योगः। सर्वप्रथमम् अस्माभिः एतत् ज्ञातव्यमस्ति यत् योगस्य स्वरूपं किं च अस्य महत्त्वम्। संस्कृत भाषायाः युज धातोः घञ् प्रत्यये कृते सति योगः इति शब्दः निष्पन्नः भवति। शब्दकोशानुसारं योग शब्दस्य उपायः ध्यानं, संगतिः, युक्तिः इत्यादयः अर्थाः भवन्ति। योगः इति शब्दः हिंदी भाषायां जोडना इत्यर्थे प्रयुज्यते। एवं शरीरस्य आत्मना सह सुष्ठुतया योजनम्, आत्मना परमात्मना सह सुष्ठुतया योजनम् इत्यादयः योग शब्दस्य अर्थाः भवितुम् अर्हन्ति। योगस्य परंपरा भारते प्राचीनकालात् एव प्रवर्तमाना अस्ति। गीतायां ज्ञानयोगस्य कर्मयोगस्य च वर्णनं प्राप्यते। भारतीय परंपरायाः षड्दर्शनेषु योगदर्शनम् अन्यतमं महत्ता विद्यते। अस्य योगदर्शनस्य प्रणेता भगवान् पतञ्जलिः विद्यते। योग सूत्रस्य प्रथमाध्याये योगस्य स्वरूपं वर्णतया उक्तं। योगश्चित्तवृत्ति निरोधः। अयम् अर्थः यत् चित्तस्य वृत्तेः निरोधः एव योगः भवति। अस्य योगस्य 8 अंगानि भवन्ति। एतानि अंगानि आहृत्य एव अष्टांगयोगः इति प्रसिद्धः। एतानि 8 अंगानि सन्ति यमः, नियमः, आसनं, प्राणायामः, प्रत्याहारः, धारणा, ध्यानं, समाधिश्च। अधुना एतेषाम् अंगानां स्वरूपविषये वयं किञ्चित् चर्चां कुर्मः। एतेषु 8 अंगेषु प्रथमम् अंगम् अस्ति यमः। यमो नाम अभावस्य। एते 5 सन्ति अहिंसा, सत्यम्, अचौर्यम्, ब्रह्मचर्यम्, अपरिग्रहश्च। एते 5 यमाः हिंसादीनां दुष्कर्मणाम् अभावरूपाः सन्ति। वर्तमानसमये एते 5 यमाः सामाजिक नीति सिद्धान्ताः सन्ति। द्वितीयो नियमः। नियमाः अपि 5 सन्ति। शौचं, सन्तोषः, तपः, स्वाध्यायः, ईश्वर प्रणिधानं चेति। शौचं हि चित्तशरीरयोः शुद्धीकरणम्, संतोषो नाम इच्छानां मर्यादा, तपः हि शीतोष्णादीनां सहनं, स्वाध्यायो हि वेदपुराणादीनाम् अध्ययनम्, ईश्वर प्रणिधानं हि ईश्वरस्य स्मरणम्। तृतीयो आसनानि। स्थिरसुखमासनम् इति सूत्रेण ज्ञायते यत् स्थिरता सुखयोः प्राप्तिरेव आसनम्। अस्य पद्मासनं, पीठासनम् इत्यादयः अनेक भेदाः भवन्ति। चतुर्थो प्राणायामः। श्वास प्रश्वास योग गतिर विच्छेदः प्राणायामः इति सूत्रानुगुणं श्वास प्रश्वासयोः गति नियन्त्रणमेव प्राणायामः। अस्य कुम्भकः, पूरकः, रेचकश्च इति 3 भेदाः भवन्ति। श्वसन नियन्त्रणं हि शरीराय ऊर्जां ददाति। पंचमो प्रत्याहारः। प्रत्याहारे हि इन्द्रियाणां बाह्यविषयेभ्यः विरमणं, मनसश्च वशीकरणम्, इन्द्रियाणां नियन्त्रणं यत् एकाग्रतायां सहायकं भवति। एतानि 5 हि बहिरंग साधनानि कथ्यन्ते। अधो वर्णितानि 3 हि अंतरंग साधनानि सन्ति। षष्ठो धारणा। देशबन्धचित्तस्य धारणा इति सूत्रानुगुणं बाह्येन अंतरंगेण वा विषयेण सह चित्तस्य बन्धः धारणा इति कथ्यते। यथा नाभिकमले, हृदयकमले वा चित्तस्य एकीकरणम्। सप्तमो ध्यानं। तत्र प्रत्येकतानता ध्यानम् इति सूत्रेण ज्ञायते यत् ध्येयाकार चित्तवृत्तिरेव ध्यानम् इति कथ्यते। ध्यानेन हि मनः शान्तं भवति। अष्टमो समाधि। शुद्ध चैतन्यावस्था यस्मिन् मनः आत्मा चैकं भवति, अत्र हि ध्यानं ध्येय रूपं भवति। अत्र हि ध्यात्री ध्यान ध्येयेषु केवलं ध्येयमेव अवशिष्यते। अन्ये 2 च तद्रूपे एव भवतः। एवं एतानि 8 अंगानि योग मार्गस्य प्रतिनिधित्वं कुर्वन्ति। इमानि च मनुष्यान् आत्मजागृतिम्, आध्यात्मिक वृद्धिं च प्रतिनेति। योग दर्शनम् अतिरिच्य बौद्ध जैन दर्शनयोरपि योगस्य वर्णनं प्राप्यते। बौद्ध दर्शने वर्णिते अष्टांग मार्गे सम्यक व्यायामस्य सम्यक समाधेश्च वर्णनं प्राप्यते।
जैनदर्शने अपि ध्यानस्य प्रसंगे पिण्डस्थ पदस्थादीनाम् आर्त रौद्रादीनां ध्यानानां वर्णनं प्राप्यते। जैनदर्शने वर्णिते शुक्ल ध्यानस्य स्वरूपं तु योगदर्शनस्य समाध्यासः नितान्तं साम्यं भजते। अनेन वर्णनेन इदं स्पष्टमस्ति यत् योगस्य परम्परा तु भारते प्राचीनकालात् एव प्रचलति स्म। मध्ये एषा परम्परा किञ्चित् न्यूना जाता, जनानां योगं प्रति रुचि क्षीणा जाता, परं 21वीं शताब्द्यां पुनः योगस्य इयं परम्परा बलवती जाता। अद्य तु वयं द्रष्टुं शक्नुमः यत् ग्रामेषु, नगरेषु, महानगरेषु च बालाः, यूनः, युवतयः, वृद्धाश्च कदाचित् गृहेषु, कदाचित् उद्यानेषु, कदाचित् कार्यस्थलेषु च प्रतिदिनं योगं कुर्वन्ति। अत्र श्रेयोभाजः बाबा रामदेवादयः योगगुरवः सन्ति, येन सम्पूर्ण भारते योगस्य महान् प्रचारः कृतः। अनेन सहैव यशस्विनां प्रधानमन्त्रिणां श्रीमतां नरेन्द्र मोदी महाभागानां नेतृत्वे केन्द्र सर्वकारेण अपि न केवलं भारते अपितु सम्पूर्ण विश्वे योगस्य प्रचार प्रसारयोः महान् प्रयत्नं विहितः। एषां भागीरथ प्रयत्नेरैव 15,200 वर्षतः आरभ्य प्रतिवर्षं जून मासस्य 21तमे दिनाङ्के विश्व योग दिवसस्य आयोजनं भवति। श्रीमतां मोदी महाभागानाम् अन्येषां योग गुरूणाम् अहर्निशं प्रयासेरैव अयं दिवसः विश्वस्य प्राप्यः सर्वेष्वपि देशेषु आयोज्यते। 14,200 वर्षे सितंबर मासस्य 27तमे दिनाङ्के संयुक्तराष्ट्रसङ्घस्य महासभायाम् अन्ताराष्ट्रिय योग दिवसस्य आयोजनस्य महत्त्वं प्रतिपादयता श्रीमता मोदी महाभागेन कथितम्। योगः भारतस्य प्राचीन परम्परायाः अमूल्योपहारः अस्ति। योगः शरीर मनसो एकतायाः प्रतीकः अस्ति। मनुष्य प्रकृत्योः समञ्जसः अस्ति। अनेन योगेन न केवलं विचाराणाम् अपितु शरीरस्यापि हितं भवति। अयं केवलं व्यायामः नास्ति, अपितु आत्मनः जगता प्रकृत्या च सह आविष्कारः अस्ति। अनेन जीवनशैल्यां परिवर्तनेन सह जलवायु परिवर्तनस्य अपि समस्यायाः समाधानं भवितुम् अर्हति। एहि वयम् अन्ताराष्ट्रिय योग दिवसस्य दिशायां कार्यं कुर्मः। सर्वकारस्य प्रयासेनैव 14,200 वर्षे दिसंबर मासस्य 11 दिनाङ्के संयुक्तराष्ट्रसङ्घस्य 70,100 देशाः जून मासस्य 21तमे दिनाङ्के अन्ताराष्ट्रिय योग दिवसस्य प्रस्तावस्य अनुमोदनं कृतवन्तः। भारतस्य एषः प्रस्तावः 90 दिवसेषु नितान्तं बहुमतेन पारितः, यः संयुक्तराष्ट्रसङ्घस्य प्रस्तावितं दिवसं पारयितुं न्यूनतमः समयः अस्ति। 5,200 वर्षे जून मासस्य 21तमे दिनाङ्के न केवलं भारते अपितु सम्पूर्ण विश्वे अन्ताराष्ट्रिय योग दिवसस्य अभूतपूर्व आयोजनम् अभवत्। दैहल्यां राजपथि 37,000 जनाः योगाभ्यासे भागं गृहीतवन्तः, अपि च 64 देशानां नागरिकाः अस्मिन् समारोहे सम्मिलितवन्तः। एवं अस्मिन् अवसरे भारते 2 विश्वकीर्तिमाने अपि स्थापिते। ततः आरभ्य इदानीं पर्यन्तं विश्वयोग दिवसस्य इदम् आयोजनं सम्पूर्ण विश्वे सोत्साहं प्रचलति। विश्वयोग दिवसम् अतिरिच्य भारत सर्वकारेण मुख्यतया आयुष मन्त्रालयस्य माध्यमेन योगस्य प्रवर्धनार्थं देशीय अन्ताराष्ट्रिय स्तरयोः महत्त्वपूर्णं बहुपक्षीयं च योगदानं कृतम् अस्ति। एतेषु प्रयासेषु आर्थिक समर्थनं, शैक्षिक परिकल्पनाः, अनुसन्धानं, जनजागरण अभियानानि च सन्ति। राष्ट्रीय आयुष मिशन इति केंद्र प्रायोजित योजना राज्य अथवा केंद्र शासित प्रदेश सर्वकारेभ्यः विभिन्न क्रियाकलापानाम् आर्थिक सहायतां प्रदाति, यत्र योग सदृशानाम् आयुष व्यवस्थानां प्रचारः विकासः च अन्तर्भवति। अस्मिन् आयुष अस्पतालानाम् अथवा औषधालयानाम् उन्नयनम्, आयुष स्वास्थ्य कल्याण केन्द्राणां स्थापनं च अन्तर्भवति। आयुर्स्वास्थ्य योजनानां सर्वकारः योग सुविधानां स्थापनार्थम् उन्नयनार्थं च योग सहितस्य अनुसन्धान विकास क्रियाकलापानां सञ्चालनार्थं संस्थानां च आर्थिक सहायतामपि प्रदाति। अपि च भारत सर्वकारेण सूचनायाः, दूरदर्शन, आकाशवाणी प्रभृतिभिः माध्यमैः सार्वजनिक कार्यक्रमैः योग विषये जागरूकताम्
उत्थापयितुम् अनेके कार्यक्रमाः प्रस्तूयन्ते। योगस्य शिक्षायै अपि सर्वकारः नैकान् प्रयासान् विदधाति। आयुष मंत्रालयेन स्थापिता योग प्रमाणीकरण बोर्ड इति संस्था योग व्यावसायिकानां कृते अंतर्राष्ट्रीय स्तरेण मान्यता प्राप्तं प्रमाणीकरणं प्रदाति तथा च संस्थानानां मान्यतां ददाति। शिक्षणं व्यवहारे च गुणवत्ता मानकान् सुनिश्चितं करोति। एतेन शास्त्रीय योगस्य करियर कौशल रूपेण प्रचारः अपि भवति। राष्ट्रीय पाठ्यक्रम रूपरेखायां स्वास्थ्यस्य शारीरिक शिक्षायाः च अभिन्न भागरूपेण योगस्य अनुशंसा भवति। NCERT विद्यालय बालानां कृते एकीकृत पाठ्यक्रमाः पुस्तकानि च विकसति। UGC संस्थायाः विश्वविद्यालयेषु योग शिक्षायाः अभ्यासस्य च प्रवर्धनार्थम् अनेकाः योजनाः सन्ति। उपकरणानां कृते अनुदानं प्रदातुं, प्रशिक्षकाणां कृते मानदं दातुं जागरूकता कार्यक्रमस्य आयोजनं च भवति। एतानि कार्याणि अतिरिच्य भारत सर्वकारेण योगस्य क्षेत्रे अनुसन्धानार्थं डिजिटल माध्यमेन योगस्य प्रसाराय च बहूनि कार्याणि प्रवर्तमानानि सन्ति। इयम् उक्तिः संस्कृत जगति प्रसिद्धा अस्ति यत् शरीर माध्यम खलु धर्म साधनम्। अयम् आशयः यत् यावत् शरीरं स्वस्थं न भवति तावत् मनुष्याय किमपि न रोचते। स्वास्थ्यमेव मनुष्याणां परमं धनम् अस्ति। अस्य स्वास्थ्यस्य रक्षणाय योगः आवश्यकः अस्ति। वैज्ञानिकाः अपि कथयन्ति यत् योगः शरीरस्य मनसः च स्थापनाय स्वास्थ्याय आवश्यकः। सूर्य नमस्कारादीनि आसनानि शरीरे मार्दवम् आनयन्ति, अपि च एभिः सर्वत्र रक्तसञ्चारः समीचीनतया भवति। एभिः आसनैः शर्करा, रक्तचाप, हृदयसम्बद्धाः रोगाः दूरीभवन्ति। प्राणायामैश्च मनसः शक्ति, चित्तस्य एकाग्रता च वर्धते। एवं वयं वक्तुं शक्नुमः यत् योगः भारतस्य प्राचीनः विधिः अस्ति। अद्यत्वे योगस्य महत्त्वं सर्वे जानन्ति, अपि च सम्पूर्णे विश्वे योगः लोकप्रियः अस्ति। अस्माभिः अपि आत्महिताय योगः उपादेयः। यदि सम्पूर्ण विश्वः योगं स्वीकरिष्यति तर्हि न केवलं सर्वेषां स्वास्थ्य संरक्षणं भविष्यति, अपितु युद्ध प्रदूषणादीनां समस्यानाम् अपि समाधानं भवितुम् अर्हति। सर्वेषां योगधारणेन एवं गीतायां वर्णितं योगः कर्मसु कौशलम् इति उपदेशः सार्थकतां प्राप्स्यति। सर्वेषां पुनरेकवारं योग दिवसस्य शुभकामनाः।